ఆకస్మిక గండములు తీవ్ర అనారోగ్యము ప్రమాదములు తీవ్ర ఆర్థిక నష్టములు సంభవించినప్పుడు ఈ స్తోత్రం పారాయణం ప్రతిరోజు చేయండి త్వరలోనే మీకు మంచి జరుగుతుంది దుర్గా అపదుద్దార స్తోత్రం నమస్తే శరణ్యే శివే సానుకంపే నమస్తే జగత్వాపికే విశ్వరూపే నమస్తే జగద్వంద్య పాదారవిందే नमस्ते जगत्तारिणि त्राहि दुर्गे नमस्ते जगच्चिन्त्य मानस्वरूपे नमस्ते महायोगी विज्ञानरूपे नमस्ते नमस्ते सदानन्दरूपे नमस्ते जगत्तारिणि त्राहि दुर्गे न अनतस्य दिनस्य दीनस्य तृणतुरस्य भीतस्य बद्धस्य जन्तोः त्वं देवी विस्तार्य कर्त्री कर्त्रे नमस्ते जगत्तारिणी त्राही दुर्गे आरण्ये रणे दारण्ये शत्रुमध्ये अनले सागरे प्रान्तारे राजगृहे त्वं येकगतिर्देवी निस्तारनौका नमस्ते जिगत्तारिणी त्राहिदुर्गे अपारमहादुस्तारै त्वन्त्घोरे विपत्सागसागरे मजितां देही भजां त्वं एकगतिर्देवी निस्तारहेतुरे नमस्ते जगत्तारिणी त्राहे दुर्गे नमःषट् चण्डदुर्दुर्दण्डलीलसमुत्खण्डितखण्डितशेषतशत्रो त्वं एकगतिर्देवी विनिस्तारबीजं नमस्ते जगत्तारिणी त्राहि दुर्गे त्वमेव वाहभावधृतसत्यवादिन्य मे याजिता क्रोधन् क्रोद्रनिष्ठा इडापिङ्गडापिङ्गळत्वं सुष्णुमाञ्च शु, नाडी नमस्ते जगत्तारिणी त्राहि दुर्गे नमो देवी दुर्गे शिवे भीमनादे सर, सरस्वत्य रुन् रुन्धत्यमोघस्वरूपे विभूति शचीकालरात्रिः सतित्वं नमस्ते जगत्तारिणी दुर्गे शरणमासी सुर सुराणां सिद्धं विद्याधारणं मुनिमनुजापशूनां दस्त्युभिस्त्रासितानां नृपतिगृहगतानां व्याधिभीया पीडिता पीडितानां त्वमसि शरणे शरणमेका देवी दुर्गे प्रसीद प्रसीद इति श्री दुर्गा आपाद स्तोत्रं सम्पूर्णम्